अध्याय। राजा सुबाहु का राजाओं से अपनी कन्या की इच्छा बताना, युधाजित का क्रोधित होकर सुबाहु को फटकारना तथा अपने दौहित्र से शशिकला का विवाह करने को कहना, माता द्वारा शशिकला को पुनः समझाना किंतु शशिकला का अपने निश्चय पर दृढ़ रहना। व्यास उवाच सुबाहुरपि तत्श्रुत्वा युक्तमुक्त्वा तथा तया तदा चिन्ताविष्टा बभूवासो किं कर्तव्यम् अमितः परम्। संगताः पृथ्वीपाला स्वसैन्या सपरिग्रहाः उभिष्टाश्च मंचेषु जोधुं कामः महाबला। यदि ब्रवीमि तान् सर्वान् सुतान् नायति साम्प्रतं तथापि कोप संयुक्ता हन्तुर्मा दुष्टबुद्धयः। न मे सैन्यबलं तादृङ्ग दुर्गबलम् अद्भुतं येनाहं नृपतिं सर्वान् प्रत्यादिष्टुं युहोत्सहे। सुदर्शनः तथैकाकी सहायोधनः शिशुः किं कर्तव्यं निमग्नोऽहं सर्वथा दुःखसागरे इति चिन्तापरो राजा जगाम नृपसन्निधौ। प्रणम्य तानु उवाच अथ प्रश्रयावनतो नृपः किं कर्तव्यं नृपाकामं नैतिं मे मण्डपे सुधा बहुशः प्रेर्यमाणापि सामात्रापि मयापि च मूर्धना पतामि पादेषु राज्ञां दासो अस्मि साम्प्रतं पूजादिकं गृहीत्वाद्य व्रजन्तु सदनानि वः। ददामि बहुरत्नानि वस्त्राणि च गजान् रथान् गृहीत्वाद्य कृपां कृत्वा व्रजन्तु भवनान् युतः। न वसे मे सुता बाला यदि म्रियते खेदिता तदा मे स्यान् मह दुःखं तेन चिन्तातुरो अस्मि अहम्। भवन्तः करुणावन्तो महाभाग्या महाजसः किमेतया दुहित्रा मे मन्दया दुर्विनीतया। अनुग्राहो अस्मि वह कामः दासो अहम् इति सर्वथा सुता सुतेव मंतव्या अभवद्भिः सर्वथा मनः। व्यास उवाच श्रुत्वा सुबाहु वचनं नोचुं केचनं भूमिपा युधाजित क्रोधताम्राक्ष तम उवाच रुषन्वितः राजन् मूर्खोऽसि किं ब्रूसे कृत्वा कार्यं सुनिन्दितं स्वयंवरः कथं मोहान्द्रचितः संशयेष्यति। मिलित्वा बुभुजो सर्वे त्याहुता स्वयंवरे कथम अद्यं नृपागन्तुं योग्यास्ते स्वगृहान् प्रति। अमान्या नृपान् सर्वास्त्वं किं सुदर्शनाय वै दातुमिच्छामि पुत्रीञ्च किमर् नार्यं मतः परं विचार्यं पुरुषेणादौ कार्यं वै शुभ ईक्षिता। आरब्धव्यं त्वया ततो कृतं राजन् जानता एतान् विहाय नृपतिन् बलवाहन संयुक्तान् वरं सुदर्शनं कर्तुं कथम् इच्छसे साम्प्रतम्। आं त्वां हन्मि पापिष्टं तथा पश्चात् सुदर्शनं दौहित्रा याद्यं ते कन्या दास्यामीति विनिश्चयः। मयि तिष्ठतः को अन्यो अस्ति यः कन्या हर्तुम् इच्छति। सुदर्शन क्रियान् अद्य निर्धनो निर्बलः शिशुः भरद्वाज आश्रमे पूर्वं मुक्तो मुनिकृते मया नाद्यां मोचयिष्यामि सर्वथा जीवितं शिशो तस्माद् विचार्यं सम्यक् त्वं पुत्र्या च भार्यया सह दौहित्राय प्रियां कन्यां देहि मे सुभ्रुवं किल
संबंधी भवतत्वा दत्वा त्वं पुत्रीम् एतां मनोरमाम् उचाश्रयः प्रकर्तव्यः सर्वथा शुभम् इक्षता सुदर्शनाय दत्त्वा त्वं पुत्री प्राणप्रिया शुभाम् एकाकिने अपि राज्यान् किं सुखं प्राप्तुम् इच्छसि कुलभित्तं बलं रूपं राज्यं दुर्गं सुहृज्जनं दृष्ट्वा कन्या प्रदातव्या नान्यथा सुखं मृक्षति परिचिन्त्य धर्मत्वं राजनीतिश्च शाश्वतीं कुरु कार्यं यथा योग्यं मा कृथा आमतिम् अन्यथा सूर्यदशे ममात्यर्थं हितं ते ब्रवीमहं समानय सुतां राजन्मण्डपे तां सखीवृतान् सुदर्शनमृते चेनं वरिष्यन्ति यदाप्यसौ विग्रहो मे तदा न साद विवाहो वस्तु तवेप्सितः अन्ये नृपतयः सर्वे कुलीना सबला समाः विरोधः कीदृशस्त्वेन न वृणोद्यादि नृपोत्तमम् अन्यथाहं करिष्येऽहम् अद्य बालत कन्या इमां शुभाम् भवनं गत्वा भार्या प्राशुचावृतः पुत्रीं ब्रूहि सुधर्मघ्ये कलहे सम उपस्थिते किं कर्तव्यं मया शक्यं त्वदोषोऽस्मि सुलोचने व्यासोवाच सा श्रुत्वा पतिवाक्यं तु गत्वा प्रासुतान्निकं वत्से राजाति दुःखितार्थं पिता ते अद्यापि वर्तते तदर्थं विग्रहं कामं समुत्पन्नो वदि भूभृतान् अन्यवरः शुश्रोणि सुदर्शनमृते नृपः यदि सुदर्शनं वत्से हठात् त्वं वै वरिष्यासि युधा जित्वा च मां चैव हनिष्यति बालन्युतः सुदर्शनं च राजासौ बलमत्तः प्रतापवान् द्वितीयस्ते पतिः पश्चात् भविता कलहे सति तस्मात् सुदर्शनं त्यक्त्वा वरयान्यं नृपोत्तमम् सुखमिच्छसि चेन्मह्यं तुभ्यं वा मृगलोचने इति मात्रा बोधिता त्वां पश्चात् राजा अपि बोधयेत उभयोर्वचनं श्रुत्वा निर्भयो वाच कन्यवाच सत्यम् उक्तं नृपश्रेष्ठ जानासि च व्रतं मम नान्यं वृणोमि भूपाल सुदर्शनमृते क्वचित् बिभेषि यदि राजेन्द्र नृपेभ्यः किल कातरः सुदर्शनाय दत्त्वा मां विसर्जय पुराद्वये स मां रथे समारोप्य निर्गमिष्यति ते पुरात् भवितव्यं तु पश्चाद् वै भविष्यति न च अन्यथा नात्र चिन्ता त्वया कार्या भावितव्ये ये नृपोत्तमः यदा अभावि तद्भवत्येव सर्वथात्र न संशय राजोवाच न पुत्री शासं कार्यं मतिभिः कदाचनं बहुभिन्नं विरुद्धभ्याम् इति वेदविदोः विस्रक्ष्यामि कथं कन्यां दत्त्वा राजसुताय च राजनो वरसंयुक्ता किन्नु कुर्यात् साम्प्रतं यदि ते रोचते वत्से परं संविदधाम्यहं जानकेन यथा पूर्वं कृतं सीता स्वयंवरे शैवं धनुर्यथा तेन धृतं कृत्वा पणं तथा अहम अपि तन्वाङ्गिः करोमि अहम दुरासदन् विवादोज्जेन राज्ञं वैकृते सति समं व्रजेत पालयिष्यति यः कामं स ते भर्ता भविष्यति सुदर्शनः तथा अन्यो या वह कश्चित् बलवत्तरः पालित्वा पणं त्वां वैवरयिष्यति सर्वथा एवं कृते नृपाणां तु विवादः शमितो भवेत् सुखेनाहं विवाहं ते करिष्यामि ततः परं कन्युवाच सन्देहेनैव मज्जामि
मूर्खकृत्यामि इदं मतः मया सुदर्शनं पूर्वं धृतश्चेतासि नान्यथा कारणं पुण्य पापानां मन एव महीपते मनसा विधृतं त्यक्त्वा कथम अन्यं प्रेपितः कृते पणे महाराज सर्वेषां वसगाह्यम् एकः पालित्वा द्वौ या बहवो वा भवन्ति चेत् किं कर्तव्यं तदा तातः विवादे सम उपस्थिते संशयाधिष्ठितो कार्यं मतिं नाहं करोमि यतः मां चिन्तां कुरु राजेन्द्र देहि सुदर्शनाय मां विवाह विविधा कृत्वा संविधास्यति चण्डिका यन्नाम कीर्तनाद्देव दुःखौघो विलयं व्रजेत तां स्मृत्वा परमां शक्तिं कुरु कार्यमत इन्द्रितः गत्वा वदः नृपेभ्यस्त्वं कृताञ्जलि पुटो अद्य वै आगन्तव्यं च श्वः सवैरैः भूपैः स्वयंवरे इति उक्त्वा त्वं विसृजाशु सर्वं नृपतिमण्डलं विवाहं कुरु राज्ञो मे वेदोक्तं विधिना नृपः परिवर्यं यथा योग्यं दत्त्वा तस्मै विसर्जय गमिष्यति गृहीत्वा मां ध्रुवसन्धि सुतः किल कदाचिते नृपा क्रुद्धा संग्रामं कर्तुम् उद्यतः भविष्यन्ति तदा देवी साहाय्यं न करिष्यति सोऽपि राजसुतं तैः तु संग्रामं संविधास्यति दिवान् मृते तस्मिन् अरिष्यामि अहम् अर्पितः स्वस्ति ते अस्तु गृहे तिष्ठ दत्त्वा मां ससैनिकः एकैवाहं गमिष्यामि तेन सार्धं रिरंसया व्यास उवाच इति तस्या वचः श्रुत्वा राजासौ कृतनिश्चय मतिं चक्रे तथा कर्तुं विश्वासं प्रतिपद्य स इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रस्यां संहितायां तृतीयस्कन्धे कन्या स्वपितरं प्रति सुदर्शनं सह विवाहार्थं कथनं नाम एकविंशोऽध्यायः। अथ द्वितीयोऽध्याय द्वाविंशोऽध्यायः। शशिकला का गुप्त स्थान में सुदर्शन के साथ विवाह की बात जान करके राजाओं को सुबाहु के प्रति क्रोध प्रकट करना तथा सुदर्शन का मार्ग रोकने का निश्चय करना। व्यास उवाच श्रुत्वा सुता वाक्यं निन्दितात्मा नृपाश्च गत्वा निपतिः जगाद वर्धन्तु कामं शिबिराणि भूपा सोवा विवाहं किल संविधास्यै भक्ष्याणि पेयानि मयार्पितानि गृह्णन्तु सर्वे मयि सुप्रसन्ना शोभावि कार्यं किल मण्डपे अत्र समेत्य सर्वैर्यः संविधेयम् नायन्ति पुत्रे किल मण्डपे अद्य करोमि किं भूपतो अत्र कामनं प्रातः समाश्वास्य सुतां नयिष्ये गच्छन्तु तस्माच्छित विराणि भूपाः न विग्रहो बुद्धिमता निजाश्रिते कृपा विधेया सततं ह्यः पत्ते विधायतां प्रातरर्यानिश्यये सुतां तु गच्छन्तु नृप यथेष्टम् इक्षेपणः वा परिचिन्त्य चित्ते प्रातः करिष्यामि अथ संविवाहं सर्वैः समएतादत्र नृपय समेतैः स्वयंवरं सर्वम् एतन् कार्यं श्रुत्वा निपास्ते विस्तथं विदित्वा वचो यजौ स्वानि निकेतनानि विधाय पार्श्वे नगरस्य रक्षां चक्रो क्रिया मध्यदिनोदिताश्च सुबाहु अप्यार्जनैः समेतस्य कार्याणि विवाहकाले पुत्रीं समाहूय गृहे सुगुप्ते पुरोहितैः वेदविदां वरिष्ठैः स्नानादिकं कर्मं वरस्य कृत्वा विवाहभूषाकरणं तथैव अनाप्य वेदीरचिते गृहे वै तस्याहनां भूमि पतिश्चकार।
सविस्तर चाचमनीयम् अर्घे वस्त्रद्वयं गामथ कुण्डले द्वये समर्पये तस्मै विधिं नरेन्द्र एक्ष सुता दानमहीन सत्त्व सो अपि गृहीत सर्वं मदीन चेता शशाम चिन्ताय मनोर्माया कन्यायां सुकेशी निधि कन्या कामसमा मेने तदा आत्मानम् अनुत्तमं च सुपूजितं भूषण वस्त्रादानैः वरोत्तमः तम सजीवा तदानीं निन्द्युश्च ते कौतुकमण्डपान् मुदान्तिभयाश्च सर्वे समाप्तभूषा विधि भवद्विधिज्ञा क्रियस्य तां राजसुतां सुयाने आरोप्यं नियुर्वर्षयान्निधानं चतुष्कयुक्तेन किल मण्डपे वै अग्निः समाधाय पुरोहितः स हुत्वा यथावच्च तदन्तराले आवायन्तौ कृतकौतुकौ तु वधूवरौ प्रेमहितौ निकामं लाजाभिषर्गं विविध विधाय कृत्वा हुतास्य प्रदक्षिणास्य तौ चक्रस्तु तत्र यथोचितं तदा सर्वं विधानं कुलगोत्रजातं शतद्वयं चासीजां रथानो सुभूषितं चापि सरोगसंयुक्तं ददौ नृपेन्द्र अस्तु सुदर्शनाय सुपूजितं परिवर्य विवाहे मदोत्कटान् हेमाविभूषिताश्च गजागिरे सिंहसमानदेहान् शतं सपादं नृप सूनवे असौ ददावथ प्रेमयुतौ नृपेन्द्रः दासीशतः काञ्चनभूषितः च करेणुकानं च शतं सुचारो समर्पयामास पराय राजा विवाहकाले मुदितो अनुवेलमः अदात पुनर्दात सहस्र एकं सर्वायुधै संभृतः भूषितं च रत्नानि वसांसि यथोचितानि दिव्यानि विचित्राणि तथाभिकानि ददौ पुनर्वास गृहाणि तस्मै रम्याणि दीर्घाये विचित्रतानि सिन्धूद्भवानां दुर्गोत्तमानां मदात सहस्राद्वितीयं सुरम्यं कमलेकानां च शतत्रयश्च वै प्रत्यादिशद भारभृतां सुचारुः शतद्वयं वै शकटोत्तमानां तस्मै ददौ धान्य रसै प्रपूरितं मनोरमां राजसुतां प्रणम्य जगादवाक्यं भीताञ्जलिः पुरः दासो अस्मि ते राजसुते वरिष्ठे तद्ब्रूयात् स्यात् मनोगतं ते तं चारुवाक्यं निजगाद शापे स्वस्थस्तु ते भूपकुलस्य बुद्धे सम्मानिताहं मम सूनवे त्वया दत्तायतो रत्नवरा सुकन्या न बन्दिपुत्री नृप मागधीवा स्तोमीह किं त्वां स्वजनं महत्तरं सुमेरुतुल्यमस्तु कृतं सुतो अद्य मे सम्बन्धिना भूपतिनोत्तमेन अतिविचित्रं नृप ते चरित्रं परं पवित्रं तौ किं वदामि भ्रष्टराज्याय सुताय मे अद्य दत्ता त्वया पूज्य सुता वरिष्ठा वनादिवासाय किलाधनाय पित्राविहीनाय विषण्यकाय सर्वानिमान् भूति पतिन्निविहाय फलशनायार्थबीज विवर्धिताय समानवित्ते अथ कुरे बले च ददाति पुत्री निपतिश्च भूपा
न कोऽपि मे भूपः श्रुतेरर्थहीने गुणान्विता रूपवतीश्च दद्यात् वैरं तु सर्वैः सह संविधाय नृपैश्च वायुबल संयुक्तैश्च सुदर्शनाय सुतार्पिता मे किं वर्णे धैर्यमिदं त्वदीयं निशम्यं वाक्यानि नृपप्रहृष्ट कृताञ्जलिर्वाक्यम् उवाच भूयः गृहाण राज्यं मम सुप्रसिद्धं भवानी सेनापति अद्य चाहं न उचे न नोचेत धर्म प्रतिगृह पात्र सुतन्विता राज्य फलानि बुभुक्ष्व विहाय वाराणसी का निवासम बने पुरे वास मतो न मे अस्ति निपास्तु सत्येनैव रुषान्विता वै गत्वा करिष्ये प्रथमं तु सान्त्वनं ततः परं द्वापराव भावौ न उचेतौ युद्धमहं करिष्ये जया जयो देववसौ तथापि धर्मे जयो नैव कृते अपि धर्मे तेषां किला धर्मवतां नृपाणां कथं भविष्यन्ति अनुचिन्तनं वै आकर्णं तद्भाषितम् अर्थवच्चं जगादवाक्यं हितकारकं तं मनोरमां मानम् अवाप्य तस्मात् सर्वात्मना मोदयुता प्रसन्नः राजच्छिवं देते अस्तु कुरुष्व राज्यं त्यक्त्वा भयं त्वं स्वसुतैः समेतः सुतोऽपि ते नूनम् अवाप्य राज्यं साकेतपुर्यां प्रचरिष्यति इह विसर्जय शान्ति सद्य गन्तुं शिवं भवानी तव संविधास्यति न कापि चिन्ता मम भूपं वर्तते संचिन्तन्त्या परम् अंबिका वै दोषागता विविध वाक्यपदैरशालैः अन्योन्यभाषणं पदैः मृदोपमैश्च प्रातः नृपाः समाधिगम्य कृतं विवाहं रोषान्विता नगर वाह्यगता च फोचु अद्यैव तं नृपकलङ्कधरश्च हत्वा बालं तथैव किल तं न विवाहयोग्यं गृहीणं तां सचकलां नृपतेश्च लक्ष्मी लज्जामाप्यं निजं सद्म कथं व्रजेमि शृण्वन्तु तूर्यनिन्दान् किलं वाद्यमानः शङ्खस्वना विभवन्ति मृदङ्गशब्दा गीतध्वनि च विविधं नियमस्वनं च वन्द्यामहे नृपतेः अत्र कुतो विवाहः अस्मान् प्रतार्थः वचनैः विधि वच्चकारः वैवाहिकेन विविधा करपीडनं वै कर्तव्यमत किम् अहो प्रविचिन्तयन्तु भूपा परस्परं मत च समर्थयन्तु एवं वदास्तु निपतिषु अथ कन्निकाया कृत्वा विवाह विधि साम्प्रतं प्रभावः भूप निमन्त्रयितु उमासु जगाम राजा काशीपति स्वहृदये प्रथिता प्रभावौ आगच्छन्तं च तं दृष्ट्वा नृपा काशीपतिं तदा नोचु किञ्चित् कुरुदान् मौनमाधाय संस्थितं न गत्वा प्रणिपत्याः कृताञ्जलिः भासतः आगन्तव्यं नृपैः सर्वैः भोजनार्थे गृहे मम कन्यायासौ वृतो भूपः किं करोमि ताहितं भवद्भिः स्तो क्षमकार्यो महान्तो हि दयालवः तन्निशम्य वचस्तस्य नृपः क्रोधपरिप्लुतः प्रत्युचो भुक्तम् अस्माभिः स्वगृहं नृपते भद्र कुरु कार्याणि शेषाणि यथेष्टं सुकृतं कृतं
नृपा सर्वे प्रयान्तम् अद्य श्वानि श्वानि गृहाणि वै सुबाहुरपि तच्छ्रुत्वा जगाम शङ्कितो गृहं किं करिष्यन्ति संविघ्ना क्रुधयुक्ता निपोत्तमं गते तस्मिन् महीपालाश्च क्रूच समयं पुनः रुदध्वा मार्गं गृहीष्यामः कन्यां हत्वा सुदर्शनं केन केचनोचोः किमस्मानं हन्तुं तेन नृपेण वै दृष्ट्वा तु कौतुकं सर्वं गमिष्यामो यथागतः इति उक्त्वा ते नृपा सर्वैः मार्गमाक्रमं संस्थितां चकारोत्तर कार्याणि सुबाहु स्वगृहे ततः श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रस्यां संहितायां तृतीयस्कन्धे सुदर्शन शशिकलायोर्विवाहवर्णनं नाम द्वाविंशोऽध्याय। बोलो माँ जगदम्बा की जय। बोलो देवी भागवत महापुराण की जय।